पुरस्तात् केशवः पातु चक्री जाम्बूनदप्रभः पश्चान्नारायणः शङ्खी नीलजीमूतसन्निभः इन्दीवरदलश्यामो माधवोर्ध्वं गदाधरः गोविन्दो दक्षिणे पार्श्वे धन्वी चन्द्रप्रभो महान् उत्तरे हलभृद्विष्णुः पद्मकिञ्जल्कसन्निभः आग्नेय्यामरविन्दाभो मुसले मधुसूदनः त्रिविक्रमः कट्कपाणिर्निर्वृत्यां ज्वलनप्रभः वायव्यां वामनो वज्रीतरुणादित्यदीप्तिमान् ऐशान्यां पुण्डरीकाभः श्रीधरः पट्टसायुधः विद्युत्प्रभो हृषीकेशो ह्यवाच्यां दिशि मुद्गरी हृत्पद्मे पद्मनाभो मे सहस्रार्कः समप्रभः सर्वायुधः सर्वशक्तिः सर्वज्ञः सर्वतोमुखः इन्द्रकोपकसङ्काशः पाशहस्तोपराजितः सभाह्याभ्यन्तरं देहं व्याप्य दामोदरस्थितः एवं सर्वत्र मच्छिद्रं नाम 12 पञ्जरम् प्रविष्टोऽहं न मे किञ्चित् भजमस्ति कदाचन भजं नास्ति कदाचन ॐ नमजिति आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम् आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम् आर्तानामार्तिहन्तारं भीतानां भीतिनाशनं द्विषतां कालदण्डन्तं रामचन्द्रं नमाम्यहम् नमः कोदण्डहस्ताय सन्धीकृतशराय च खण्डिताकिलदैत्याय रामायापन्निवारिणे रामाय रामभद्राय रामचन्द्राय वेधसे रघुनाथाय नाथाय सीतायाः पतये नमः रामाय रामभद्राय रामचन्द्राय वेधसे रघुनाथाय नाथाय सीतायाः पतये नमः अग्रतः पृष्ठतश्चैव पार्श्वतश्च महाबलौ आकर्णपूर्णधन्वानौ रक्षेतां रामलक्ष्मणौ सन्नद्धः कवची खड्गी चापबाणधरो युवा गच्छन् ममाग्रतो नित्यं रामः पातु स लक्ष्मणः अच्युतानन्द गोविन्द नामोच्चारणभेषजात् नश्यन्ति सकला रोगाः सत्यं सत्यं वदाम्यहम् अच्युतानन्द गोविन्द नामोच्चारणभेषजात् नश्यन्ति सकला रोगाः सत्यं सत्यं वदाम्यहम् सत्यं सत्यं पुनः सत्यमुद्धृत्य भुजमुच्यते वेदाच्छास्त्रं परं नास्ति न दैवं केशवात् परम् शरीरे जर्जरीभूते व्याधिग्रस्ते कळेबरे औषधं जाह्नवीतोऽयं वैद्यो नारायणो हरिः आलोड्य सर्वशास्त्राणि विचार्य च पुनः पुनः इदमेकं सुनिष्पन्नं ध्येयो नारायणो हरिः कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि यदक्षरपदभ्रष्टं मात्राहीनं तु यद्भवेत् तत्सर्वं क्षम्यतां देव नारायण नमोऽस्तु ते विसर्गबिन्दुमात्राणि पदपादाक्षराणि च न्यूनानि चातिरिक्तानि क्षमस्व पुरुषोत्तमा।